शिवोऽहम् ॐ शिवोऽहम् रुद्रनामं भजेऽहम्। वीरभद्राय अग्निनेत्राय घोरसंहारः सकललोकाय सर्वभूताय सत्यसाक्षात्कारः। शम्भो शम्भो शङ्कर। ॐ शिवोऽहम् रुद्रनामं भजेऽहम् भजेऽहम्। हर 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 महादेव। ॐ नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च धूले वदाय च नमो हन्त्रे च